संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने शब्दों का अंतर्निर्णय कैसे करना यह जान लिया है। इस पाठ में हम प्रथम विभक्ति रूपों का अभ्यास करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं शब्दानाम् अन्तव्यवस्थां ज्ञातवन्तः। अकारान्त शब्दाः, इकारान्त शब्दाः, उकारान्त शब्दाः सर्वं वयं ज्ञातवन्तः। इदानीम् एकैकम् अकारान्त शब्दं वयं वदामः। एकम् अकारान्त शब्दं वदतु। वृक्षः। उत्तमम्। केशवः, गजः, अदः, प्रद्युम्नः, पुत्रः, आसन्दः, उत्तमम्। गोविन्दः, कृष्णः। उत्तमम्। विजयः, मंजुनाथः, नारायणः, अरुणः, रावणः, प्रवीणः, आदेशः, भीमः, रोहितः। बहु समीचीनम्। इदानीं सर्वे एकैकम् इकारान्त शब्दं वदन्तु। मणिः, कविः, ऋषिः, उत्तमम्। मुनिः, अग्निः, पतिः, कपिः, हरिः, गिरिः। बहु समीचीनम्। इदानीं सर्वे एकैकम् उकारान्त शब्दं वदन्तु। मधुः, अणुः, प्रभुः, उत्तमम्। साधुः, विदुः, रघुः, शिशुः, शम्भुः, गुरुः, उत्तमम्। धातुः, बिन्दुः, सेतुः, पशुः, बाहुः, पतुः, बन्धुः, जन्तुः। बहु समीचीनम्। अन्ये अपि केचन शब्दाः सन्ति। सीता, माला, गीता, राधा। एतेषां शब्दानां वर्णविभागं भवन्तः जानन्ति एव। भवती वदतु। स, स, इ, ई, त, त, आ। उत्तमम्। भवती वदतु। म, म, आ, ल, ल, आ। गीता। भवान् वदतु। ग, ग, ई, ई, त, त, आ, गीता। राधा। र, र, आ, ध, ध, आ। उत्तमम्। अत्र सर्वेषाम् अन्ते आ इति अस्ति। एते सर्वे आकारान्त शब्दाः। सीता, माला, गीता, राधा एते सर्वे आकारान्ताः शब्दाः। किमन्ताः शब्दाः? इदानीं भवन्तः एकैकम् आकारान्त शब्दं वदन्तु। रमा, वैद्या, कुञ्चिका, उत्तमम्। रसना, क्षमा, नासिका, उत्तमम्। सञ्चिका, कुसुमा, महिला, उत्तमम्। करुणा, रूपा, मदनिका, उमा, प्रार्थना, गायिका, समीचीनम्। लता, सेविका, सीता, उत्तमम्।
एवमेव अन्ये केचन शब्दाः सन्ति। वाणी, नदी, वेणी, लेखनी, एते ईकारान्त शब्दाः। वाणी, नदी, वेणी, लेखनी। इदानीम् एकैकं शब्दमपि वर्णविभागं कृत्वा भवन्तः वदन्तु। वाणी, भवती वदतु। व, आ, न, ई। नदी, भवती वदतु। न, आ, द, ई। वेणी, भवान् वदतु। व, ए, न, ई। लेखनी, भवान् वदतु। ल, ए, ख, आ, न, ई। उत्तमम्। अत्र सर्वत्र अन्ते ई इति अस्ति। वाणी, नदी, वेणी, लेखनी, एते सर्वे ईकारान्त शब्दाः। भवन्तः एकैकम् ईकारान्त शब्दं वदन्तु। धरणी, धरणी, भारती, पद्मिनी, उत्तमम्। साध्वी, उर्वी, गायत्री, उत्तमम्। कूपी, सावित्री, कटी, उत्तमम्। भिक्षुकी, सखी, मंडोदरी, उत्तमम्। पत्नी, सरस्वती, मालिनी, समीचीनम्। गौरी, जानकी, राज्ञी। उत्तमम्। एते सर्वे ईकारान्त शब्दाः। इदानीम् अन्यविध शब्दानाम् अभ्यासं कुर्मः। वनम्, पुस्तकम्। एतस्य अन्ते म इति श्रूयते, किन्तु मूलरूपं व न वन इति अस्ति। तेन कारणेन अकारान्त नपुंसकलिङ्गशब्दः, अकारान्त नपुंसकलिङ्गशब्दः। पुस्तकम्, अत्र म इति दृश्यते, किन्तु पुस्तक इति अस्ति, अ इति अस्ति इति कारणेन अकारान्त नपुंसकलिङ्ग शब्दः। वनं, पुस्तकं, नेत्रं, पत्रं, चित्रम्। एकैकम् अकारान्त नपुंसकलिङ्ग शब्दं भवन्तः वदन्तु। कंकणं, उत्तमम्। तिलकम्, आभरणं, कंकतं, शरीरं, समीचीनम्। उदरं, फेनकं, उत्तमम्। तृणं, कन्दुकम्, उत्तमम्। वस्त्रं, मुखम्, अज्ञानं, फलं, विपिनं, समीचीनम्। संवित्तं, मन्दिरं, खननम्। उत्तमम्। शब्दानाम् एकवचन बहुवचन रूपाणि वयं पूर्वमेव ज्ञातवन्तः,
इदानीम् अकारान्त पुल्लिंग शब्दस्य एकवचन बहुवचन रूपाणि वयम् इदानीम् उक्त्वा अभ्यासं कुर्मः। देवः देवाः, चालकः छात्रः भक्तः चषकः वैद्यः कूर्चः दीपः बालकः शिक्षकः विद्यालयः दर्पणः मृगः पुरुषः समुद्रः कोशः। अब आप जान गए होंगे कि अकारांत पुल्लिंग शब्दों के एक वचन और बहुवचन रूप कैसे होते हैं। इदानीं वयम् एकवचन बहुवचन रूपाणि ज्ञातवन्तः। संस्कृते द्विवचनम् अपि अस्ति। त्रीणि वचनानि एकवचनं द्विवचनं बहुवचनं। बालकः एकवचनं, बालकौ द्विवचनं, हस्तः एकवचनं, हस्तौ द्विवचनं, पादः एकवचनं, पादौ द्विवचनं, कर्णः एकवचनं, कर्णौ द्विवचनं, देवः देवौ, बालकः बालकौ, चालकः छात्रः भक्तः चषकः वैद्यः दीपः शिक्षकः विद्यालयः दर्पणः मृगः पुरुषः समुद्रः। द्विवचन संस्कृत की विशिष्टता है। हमें द्विवचन रूपों का भी ज्ञान करना चाहिए। एवं त्रीणि वचनानि बालकः बालकौ बालकाः। बालकः एकवचनं, बालकौ द्विवचनं, बालकाः बहुवचनं। बालकः बालकौ बालकाः। चालकः चालकौ चालकाः। उत्तमम्। छात्रः छात्रौ छात्राः। उत्तमम्। भक्तः भक्तौ भक्ताः। चषकः चषकौ चषकाः। दीपः दीपौ दीपाः। कर्णः कर्णौ कर्णाः। उत्तमम्। कोशः कोशौ कोशाः। रामः रामौ रामाः। युवकः युवकौ युवकाः। समुद्रः समुद्रौ समुद्राः। उत्तमम्। महाराजः महाराजौ महाराजाः। बालकः बालकौ बालकाः। समीचीनम्। कटः कटौ कटाः। पुरुषः पुरुषौ पुरुषाः। उत्तमम्। देवः देवौ देवाः। कृष्णः कृष्णौ कृष्णाः। वैद्यः वैद्यौ वैद्याः। दन्तः दन्तौ दन्ताः। इदानीं वयम् अकारान्त पुल्लिंग शब्दानाम् एकवचनं द्विवचनं बहुवचनं ज्ञातवन्तः। इदानीम् इकारान्त पुल्लिंग शब्दानाम् एकवचन रूपाणि बहुवचन रूपाणि वयं पश्यामः। कपिः बहुवचने कपयः। हरिः हरयः। मुनिः मुनयः।
कपिः कपयः हरिः हरयः मुनिः मुनयः एकवारं वदन्तु कपिः हरिः मुनिः मुनयः कपिः इति एकवचनं रूपं कपयः इति बहुवचन रूपं हरिः हरयः मुनिः मुनयः एवं इकारान्त पुल्लिंग शब्दानां बहुवचन रूपाणि भवन्ति। इदानीं वयम् इकारान्त पुल्लिंग रूपाणाम् अधिकम् अभ्यासं कुर्मः। मुनिः मुनयः मुनिः कपिः सेनापतिः ऋषिः हरिः अतिथिः अतिथयः अतिथिः मणिः अवधिः सन्धिः व्याधिः गिरिः कविः अग्निः हरि कवि कपि आदि इकारांत पुल्लिंग शब्द हैं। इनके बहुवचन रूप में हरयः कवयः कपयः ऐसे रूप होते हैं। इदानीं वयम् एकवचन बहुवचन रूपाणि पठितवन्तः। इदानीं वाक्यानि वयं वदामः। कविः लिखति कवयः लिखन्ति कपिः आरोहणं करोति कपयः आरोहणं कुर्वन्ति सारथिः आगच्छति सारथयः आगच्छन्ति। एवं एकैकवाक्यं भवन्तः वदन्तु। मुनिः गच्छति मुनयः गच्छन्ति। हरिः आगच्छति हरयः आगच्छन्ति। अतिथिः गच्छति अतिथयः गच्छन्ति। गिरिः अस्ति गिरयः सन्ति। समीचीनम्। पतिः हसति पतयः हसन्ति। मणिः पतति मणयः पतन्ति। उत्तमम्। सारथिः अस्ति सारथयः सन्ति। सेनापतिः चलति सेनापतयः चलन्ति। व्याधिः अस्ति व्याधयः सन्ति। उत्तमम्। ऋषिः तपति ऋषयः तपन्ति। समीचीनम्। हरिः युद्धं करोति हरयः युद्धं कुर्वन्ति। वयम् इदानीम् एकं सुभाषितं शृणुमः। दूरीकरोति दुरितं विमलीकरोति चेतश्चिरन्तनमघं चुलुकीकरोति भूतेषु किञ्च करुणा बहुलीकरोति सत्सङ्गतिः कथय किं न करोति पुंसां दूरीकरोति दुरितं विमलीकरोति चेतश्चिरन्तनमघं चुलुकीकरोति भूतेषु किञ्च करुणां बहुलीकरोति सत्सङ्गतिः कथय किं न करोति पुंसां सत्सङ्गतिः कथय किं न करोति पुंसां किं न करोति पुंसाम्। सुभाषितस्य अर्थः एवं भवति। लोके सर्वेषां स्नेहिताः भवन्ति एव, किन्तु सर्वेपि उत्तमाः न भवन्ति। तथापि उत्तमानाम् एव सहवासः करणीयः इति वदन्
सुभाषितकारः तस्य कारणानि वदति। सज्जनानां सहवासेन दोषाः गच्छन्ति, मनः शुद्धं भवति, अन्येषां जन्तूनाम् उपरि प्रीतिः भवति। सज्जनानां सहवासः अस्ति चेत् किं किं वयं न प्राप्नुमः, अर्थात् सज्जनानां सहवासेन वयं सर्वं प्राप्तुं शक्नुमः। सुभाषित का अर्थ सत्पुरुषों का सहवास हमारे पापों को दूर करता है, हमारे मन को शुद्ध करता है, सभी जंतुओं में करुणा बढ़ाता है। इस तरह सत्पुरुषों का सहवास और क्या क्या नहीं करता, सब कुछ करता है। अहम इदानीम् एकां कथां वदामि। एकः शिल्पी आसीत्। सः यां यां शिलां पश्यति तया शिलया शिल्पनिर्माणं कृत्वा विक्रयणं करोति स्म। एकस्मिन् दिने सः एकां महतीं शिलां दृष्टवान्। तां शिलां सः गृहम् आनीतवान्, तया भागद्वयं कृतवान्। ततः एकं भागं स्वीकृत्य तत्र शिल्पनिर्माणम् आरब्धवान्। यदा यदा शिल्पी शिलायाः अनपेक्षितभागान् दूरीकर्तुं ताडयति स्म, तदा तदा शिला किञ्चित् किञ्चित् दूरं गच्छति स्म। सः पुनः पुनः प्रयत्नं कृतवान्, किन्तु तत्र शिल्पनिर्माणं कर्तुं सः न शक्तवान्। तेन भागेन विग्रहनिर्माणं कर्तुं न शक्यते इति विचिन्त्य सः तं भागं परित्यज्य अन्यं भागं स्वीकृतवान्। अन्यस्मिन् शिलाखण्डे सः शिल्पनिर्माणार्थं प्रयत्नं कृतवान्। बहूनि दिनानि अतीतानि। तत्र एक उत्तम गणेशविग्रहं सः निर्मितवान्। सः गणेशविग्रहः मन्दिरे प्रतिष्ठापितः अभवत्। शिलायाः अन्यः भागः मन्दिरस्य पुरतः पतितः आसीत्। जनाः तं भागं स्वीकृत्य मन्दिरस्य पुरतः स्थापितवन्तः, तत्र नारिकेलभञ्जनार्थम् उपयोगं कृतवन्तः। एकदा सा शिला गणेशविग्रहं दृष्ट्वा एवम् उक्तवती, भवान् कीदृशभाग्यवान् अस्ति। जनाः भवतः एव पूजां कुर्वन्ति, भवतः कण्ठे एव जनाः मालां स्थापयन्ति, भवतः कृते एव जनाः नैवेद्यम् अर्पयन्ति, किन्तु आवां द्वौ अपि एकस्यामेव शिलायाम् आस्व। मम इदानीन्तनस्थितिं भवान् पश्यतु। प्रातःकालतः आरभ्य सायंकालपर्यन्तं जनाः मम उपरि नारिकेलभञ्जनं कुर्वन्ति। कियत् कष्टम् अहम् अनुभवामि। एवं यदा सा शिला उक्तवती तदा सः गणेशविग्रहः एवम् उक्तवान्, वस्तुतः भवतीम् एव प्रथमतया सः विग्रहनिर्माणार्थं स्वीकृतवान् आसीत्, किन्तु तस्य लघु लघु ताडनानि सोढुं भवती सिद्धा न आसीत्। यदा सः ताडनं करोति स्म तदा भवती दूरं दूरं गतवती। तेन कारणेन भवतीं त्यक्त्वा सः विग्रहनिर्माणार्थं मां स्वीकृतवान्। अहं वेदनां सोढ्वा तत्रैव स्थितवान्। सः माम् उपयुज्य उत्तम विग्रहनिर्माणं कृतवान्। मया कृत त्यागस्य फलमेव अहम् इदानीम् अनुभवामि। एतत् वाक्यं श्रुत्वा सा शिला लज्जिता अभवत्। सा शिला तदानीं चिन्तितवती, लोके केऽपि किमपि उत्तमं स्थानं प्राप्नुवन्ति चेत् ततः पूर्वं ते निश्चयेन त्यागं कृतवन्तः स्युः।
कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।